ॐ श्रीपरमात्मने नमः अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानान्याज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्गर्भं दधा्य हम संभव सर्वूता भारत सर्वोनिशुकौतेय मूर्त संभव त्रह्म मह्योनि अहम बीज प्रद पिता सजस् स्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि नमव्ययम् तत्र सत्वम् निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजौ विद्धि मोहनम् सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे सञ्जयति कर्मणि भारत ज्ञानमावृत्यतु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत् ैव रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशवुपजायते ज्ञानै यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत लोभप्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशोप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन यदा सत् वे प्रवृद्धे तु प्रलयै देहभृत् तदोत्तमविदाल्लोकान् अमलान् प्रतिपद्यते रजसि गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः निर्मलं फलं, फलम् रजसस्तु फलं दुःखम् अज्ञानन्तमसः फलम् सत्त्वात्सञ्जायते ज्ञानम् रजसो लोभयेव च प्रमादमोहौ तमसह ज्ञानमेवच ऊर्ध्वं गच्छन्ति सत्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यङ्गुभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परौ वेत्ति मद्भावं सोऽधि गच्छति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्ममृत्युजरा विमुक्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन्गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समधु कसु कस्वस्था हैं समलोष्टाश्म कांचना हैं तुल्य प्रिय प्रियों धीर तुल्य निंदात्म समस्तुति ही माना पमानयोस तुल्य हैं तुल्यों त्यागी गुणातीतः स उच्यते मां च भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्या व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायागशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः